नक्षत्रम् अभिजितिष्ठाम् तस्मिन् वयं प्रभुनाः सञ्जयेम तन्नो देवासो अनुजानन्तु कामम् श्रवणा नक्षत्रम् ओम श्रीमन्ति श्रोणामृतस्य गोपाः पुण्यावस्या उपश्रोमि वासम् मही देवी विष्णुपत्नीरान्या तपि जीवेनां विचायजामः तेरा विष्णुदुर्गायो विचक्रमे वये दिवं पृथिवीमन्तरिक्षम् तच्छृणोति श्रवैच्छमाना पुण्यकं स्तोत्रं यजमानाय महि अष्टौ देवाः वसवस्सो न्यासः चतुर्षो देवी रजनाः श्रविष्टाः एवं पान्तु रजसा पुरस्तात् संवत्सरीणाम् अमृतकं सति यज्ञं न पान्तु वसवः पुरस्तात् दक्षिणतो अभियन्तु विशाः पुण्यं नक्षत्रम् अभिसंविशासन् मानो अरादि सातन् नक्षत्रस्य राजो वर्णोऽधिराजः नक्षत्राणागं शतभिर्विशभ्यक्वशिष्ठा तौ देवेभ्यः कृणोतो दीर्घमायुः शतकं सहस्रापेक्षजानि दत्तः यज्ञो राजा वर्णोपयातो तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रकं शतभिर्विषाणा दीर्घमायुः प्रतिष्ठेषजानि पूर्वाभद्राः अज एकपालु पुरस्तात् विश्वभूतानि प्रतिमोदमानः तस्यैवा प्रसवं यन्ति सर्वे रोष्टामृतस्य गोपाः विराजमानः सविधान उग्रः आन्तरिक्षमनुहरकन्ध्यां तं सूर्यं देवमयमेकपादं रोष्टपादासु अनियन्त्य सर्वे अहिबुद्ध्याभवानेति श्रेष्ठो देवानां भगवानुषाणां तं ब्रह्मणा सोमास्य रोष्टपदासो अभिरक्षन्ति सर्वे चत्वारि एकमभिर्मदेवाः रोष्टपदासर्यां वदन्ति ये बुद्धियां परिषच्च स्तुवन्तः अहं रक्षन्ति नमो समक्षस्य रेवतीनां पुष्टिपदे पशुपापादवस्त्यौ इमानि हव्या प्रेताजुषाणा सुखेतो यानि लोयतां शुक्रान् पशून् रक्षतु देवतीनः गावो नो अश्वागो महेतु पूषा रक्षतो बहुधा विरूपं वायुं सनुदान विद्यमानाय यज्ञम् अश्विनी देवतानो तदश्विना पश्य यजोपयात् शुभं प्रविष्टौ सुयमे विश्वैः शिवनक्षत्रकं हविषाय दन्तौ मत्वा संपृक्तौ यासानं यो देवानां विषयो यज्ञवाहो विश्वस्य दोषावो अमृतस्य गोपौ तौ नक्षत्रं जुषतां लोकस्य राजा महतो महाहि प्रसन्नपन्थाम् अभयं गृह्णातु यस्मिन् नक्षत्रे यमे राजा यस्मिन् देवस्य भिन्नसन्तदेवाः फलस्य चित्रकं हविषाय जावान् अपपानां धरणी ज्वलन्त निवेशि वरस्तु कृष्णचतुर्दशी निवेशनी संगमनी वसूना विश्वरूपाणि वसून्याशेषि सहस्रभूषं समर्पयामि वयोपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा पापुष्पं पुष्पवान् प्रजावान् पशुमान् भवति ये एवं वेद योपायतनं वेद आयतनवान् भवति ओम श्री सत्यनारायण नमः समस्तोपचारान् समर्पयामि ईशत्सेन महाभाग कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा परिहारार्थं सहकुटुम्बानां सहपरिवाराणां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यार्थं पंचम पुरुषार्थ प्रेमनिधि
स्वामी महाराजाय नमः एवं समस्त वैष्णव भक्तवृंद प्रार्थनार्थे मम आत्मनः श्रुति स्मृति पुराणोक्ता फलप्राप्त्यर्थम् अस्माकं सर्वेषां संचित पाप संचित Okay, we can go. अक्षता समर्पयामि दीपं दर्शयामि हो गया आवाज. ओके प्रभु हरे कृष्ण so we start with avahana let's start with Plus the offering. The good. So now you all yeah. Okay. Om Shri Visuddhaya Namaha. Samastopadaran Samarpayami. Okay. Visuddhaya यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् समर्पयामि तयोपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा पापुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपायतनं वेद आयतनवान् भवति ओम श्री सत्यनारायण नमः समस्तोपचारान् समर्पयामि ईशत्सेन महाभाग कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विशक्सेनाय नमः विशक्सेन प्रसादं शिरसा गृह्णामि now this one
परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् Give to so now you all yeah. Okay. Om Shri Vishnudevaaya Namaha. Samastopadaran Samarpayami. Okay. Vishnudevaaya. हो गया आवाज ओके प्रभु हरे कृष्ण so we start with avahana start with plus offering the good हो गया अक्षता समर्पयामि दीपं दर्शयामि ओके प्रभु टेकन गो प्रेमानिधि गीतगायिनी यशोदा देवी श्रीमद देवदान स्वामी महाराजाय नमः एवं समस्त वैष्णव भक्तवृंद प्रार्थनार्थे मम आत्मनः श्रुति स्मृति पुराणोक्त फलप्राप्त्यर्थम् अस्माकं सर्वेषां संचित पाप परिहारार्थं सहकुटुम्बानां सहपरिवाराणां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं पंचम पुरुषार्थ